व्यास उवाच ब्रह्मलोकादुद्वभागे सर्वलोकोऽस्ति यः श्रुतः मणिद्वीपः स एवास्ति यत्र देवी विराजते सर्वस्मादधिको यस्मात् सर्वलोकोस्ततः स्मृतः पुरा पराम्बयैवायुं कल्पितो मनसेच्छया सर्वादौ निजवासार्धं प्रकृत्या मूलभूतया कैलासादधिको लोको वैकुण्ठादपि चोत्तमः गोलोकादपि सर्वास्मात् सर्वलोकोऽधिकः स्मृतः नैतत्समं त्रिलोक्यां तु सुन्दरं विद्यते क्वचित् क्षत्रीभूतं त्रिजगतो भवसन्तापनाशकम् छायाभूतं तदेवास्ति ब्रह्माण्डानां तु सत्तम बहुयोजन विस्तीर्णो गम्भीरस्तावदेव हि मणिद्वीपस्य परितो वर्तते तु सुधो दधिः मरुत्सङ्गट्टनोत्कीर्णतरङ्गशतसङ्कुलः रत्नाच्चवालुकायुक्तो जशशङ्खसमाकुलः वीचिसङ्घर्षसञ्जातलहरीकर्णशीतलः नानाध्वजसमायुक्ता नानापोतगतागतैः विराजमानः परितस्तीररत्नद्रुमो महान् तदुत्तरमयो धातु निर्मितो गगने ततः सप्तयोजन विस्तीर्णः प्राकारो वर्तते महान् नानाशस्त्रप्रहरणा नानायुद्धविशारदाः रक्षका निवसन्त्यत्र मोदमानाः समन्ततः चतुर्द्वारसमायुक्तो द्वारपालशतान्वितः नानागणैर्परिवृतो देवी भक्तियुतैर्नुप दर्शनार्दं समायान्ति ये देवा जगदीशितुः तेषां गणा वसन्त्यत्र वाहनानि च तत्र हि विमानशतसङ्घर्षघण्टास्वनसमाकुलः हयहेषाखुराघातभदिरीकृतधिम्मुखः गणैः किल किलारावैर्वेत्रहस्तैश्च ताडिताः सेवकादेव सङ्घानां व्राजन्ते तत्र भूमिपा तस्मिन् कोलाहले राजन्न शब्दः केनचित् क्वचित् कस्यचिच्छ्रूयतेऽत्यन्तं नानाध्वनिसमाकुले पदे पदे मिष्टवारि परिपूर्णसरांसि च वाटिका विविधा राजन् रत्नद्रुमविराजिताः तदुत्तरं महासारधातु निर्मितमण्डलः सालोपरो महानस्ति गगनस्पर्शियच्चिरः तेजसास्याच्च तगुणः पूर्वसालादयं परः गोपुरद्वारसहितो बहुवृक्षसमन्वितः या वृक्षजातियः सन्ति सर्वास्तात्तत्र सन्ति च निरन्तरं पुष्पयुताः सदा फलसमन्विताः नवपल्लवसंयुक्ताः परसौरवसङ्कुलाः पनसावकुलालोद्रा कर्णिकाराश्च शिंशुपाः देवदारुकाञ्चनारा आम्राश्चैव सुमेरवः लिकुचा हिङ्गुलाश्चैला लवङ्गा कट्पलास्तथा पाटलामुचुकुन्दाश्च फलिन्यो जगनेपलाः
तालास्तमालाशालाश्च कंकोला नागभद्रकाः पुन्नागापीलवस्साल्वका वै कर्पूरशाकिनः अश्वकर्णा हस्तिकर्णास्तालपर्णाश्च दाडिमाः गणिकाबन्धुजीवाश्च जम्बीराश्च कुरण्डकाः चाम्पेयाबन्धुजीवाश्च तदा वै कनकद्रुमाः कालागुरुद्रुमाश्चैव तथा चन्दनपादपाः कर्जूरायूदिकास्तालपर्णैश्चैव तदीक्षवः क्षीरवृक्षाश्च कदिराश्चिञ्चाभल्लातकास्तथा रुचकाकुटजावृक्षा बिल्ववृक्षास्तदैव च तुलसीनां वनान्येवं मल्लिकानां तदैव च इत्यादितरुजातीनां वनान्युपवनानि च नानावापीशतैर्युक्तान्येवं सन्ति धरादिपा कोकिलारावसंयुक्ता गुञ्जद्भ्रमरभूषिताः निर्यासस्राविणः सर्वे स्निग्धश्चायास्तरूत्तमाः नानाऋतुभवा वृक्षा नानापक्षिसमाकुलाः नानारसस्राविणीभिर्नदीभिरतिशोभिताः पारावतसुखव्रातसारिकापक्षमारुतैः हंसपक्षसमुद्भूतव्रातव्रातैश्च लद्रुमम् सुगन्धग्राहिपवनपूरितं तद्वनोत्तमम् सहितं हरिणीयूदैर्धावमानैरितस्ततः नृत्यद्बर्हिकदम्बस्य केकारा वै शुकप्रदैः नादितं तद्वनं दिव्यं मधुस्राविसमन्ततः कांस्यशालादुत्तरे तु ताम्रशालः प्रकीर्तितः चतुरस्रः समाकार उन्नत्या सप्तयोजनः द्वयोस्तु शालयोर्मध्ये सम्प्रोक्ता कल्पवाटिका एषां तरूणां पुष्पाणि काञ्चनाभानि भूमिपा पत्राणि काञ्चनाभानि रत्नबीजफलानि च दशयोजनगन्धोहि प्रसर्पति समन्ततः तद्वनं रक्षितं राजन् वसन्तेन तु नानिशम् पुष्पसिंहासनासीनः पुष्पच्छत्रविराजितः पुष्पभूषाभूषितश्च पुष्पासवविघार्णितः मधुश्रीर्माधवश्रीश्च द्वे भार्ये तस्य सम्मते क्रीडतस्मेरवदने समस्तबककन्दुकैः अतीवरम्यं विपिनं मधुस्राविसमन्ततः दशयोजनपर्यन्तं कुसुमामोदवायुना पूरितं दिव्यगन्धर्वैः साङ्गनैर्गानलोलुपैः शोभितं तद्वनं दिव्यं मत्तकोकिलनादितम् वसन्तलक्ष्मीसंयुक्तं कामिकामप्रवर्धनम् ताम्रशालादुत्तरत्र सीसशालः प्रकीर्तितः समुच्चाय स्मृतोऽप्यस्य सप्तयोजनसङ्ख्यया सन्तानवाटिका मध्ये शालयोस्तु द्वयोर्नुप दशयोजनगन्धस्तु प्रसूनानां समन्ततः हिरण्याभानि कुसुमान्युत्पल्लानि निरन्तरम्
अमृत द्रव संयुक्त फलानि मधुराणि च ग्रीष्मर्तुर्नामकस्तस्य वाटिकाया नृपोत्तमा शुक्रश्रीच शुचिश्रीच द्वे भार्ये तस्य सम्मते संतापत्रस्तलोकास्तु वृक्षमूलेषु संस्थिताः नानासिद्धैः परिवृतो नानादेवैः समन्वितः विलासिनीनां वृन्दैस्तु चन्दनद्रवपङ्किलैः पुष्पमालाभूषितैस्तु तालवृन्तकराम्बुजैः प्राकारशोभितो राजन् सीतलाम्बुनिषेविभिः शीसालादुत्तरत्राप्यारकूटमयशुभः प्राकारो वर्तते राजन्मुनियोजनधैर्यवान् हरिचन्दन वृक्षाणां वाटी मध्ये तयो स्मृता सालयोरदिनाधस्तु वर्षर्तुर्मेघवाहनः विद्युत्पिङ्गलनेत्रश्च जीमूतकवच स्मृतः वज्रनिर्घोषमुखरश्चेन्द्रधन्वासमन्ततः सहस्रशो वारिधारा मुञ्चन्नास्ति गणावृतः नभश्रीचन्नभस्य श्रीस्वरस्यारस्य मालिनी अम्बादुलानिरत्नीश्च भ्रामन्ति मे गयन्तिका वर्षयन्ति च पुनिका वारिधारा च सम्मताः वर्षर्तो द्वादश प्रोक्ता शक्तयो मदविह्वलाः नवपल्लव वृक्षाश्च नवीनलतिकान्विताः हरितानि तृणान्येव वेष्टितायैर्धराखिला नदीनदप्रवाहाश्च प्रवहन्ति च वेगतः सरांसि कलुषाम्भूनि रागिचित्तसमानि च वसन्ति देवासिद्धाश्च ये देवी कर्मकारिणः वापी कूपतटाकाश्च ये देव्यर्धं समर्पिताः ते गणानि वसन्त्यत्र सविलासाश्च साङ्गनाः आरकूटमयादग्रे सप्तयोजनदैर्घ्यवान् पञ्चलोहात्मकः सालो मध्ये मन्दारवाटिका नानापुष्पलताकीर्णा नानापल्लवशोभिता अधिष्ठाता सम्प्रोक्ता शरदृतुरनामयः इषुलक्ष्मीरूर्जलक्ष्मीर्द्वे भार्ये तस्य सम्मते नानासिद्धा वसन्त्यत्र साङ्गना सपरिच्छदाः पञ्चलोहमयादग्रे सप्तयोजनदैर्घ्यवान् दीप्यमानो महाशृङ्गैर्वर्तते रौप्यसालकः पारिजाताटवी मध्ये प्रसूनस्तबकान्विता दशयोजनगन्धीनि कुसुमानि समन्ततः मोदयन्ति गणान् सर्वाण्ये देवी कर्मकारिणः तत्रादिनादः सम्प्रोक्तो हेमन्तर्तुर्महोज्ज्वलः सगुणः सायुधः सर्वान् रागिणो रञ्जयन् नृपा सहस्रीच सहस्य श्रीर्द्वे भार्ये तस्य सम्मते वसन्ति तत्र सिद्धाश्च ये देवी व्रतकारिणः रौप्यसालमयादग्रे सप्तयोजनदैर्घ्यवान् सौवर्णसालसम्प्रोक्तस्तप्तहाटककल्पितः मध्ये कदम्बवाटी तु पुष्पपल्लवशोभिता कदम्बमदिराधारा प्रवर्तन्ते सहस्रशः याभिर्निप्पीतपीताभिर्निजानन्दोऽनुभूयते तत्रादिनादः सम्प्रोक्तः शैशिरर्तुर्महोदयः तपःश्रीचत्त
तपस्य श्रीर्द्वे भार्ये तस्य सम्मते मोदमानः सहैताभ्यां वर्तते शिशिराकृतिः नानाविलास संयुक्तो नानागणसमावृतः निवसन्ति महासिद्धा ये देवी दानकारिणः नानाभोगसमुत्पन्ना महानन्दसमन्विताः साङ्गना परिवार्यैस्तु सङ्गसः परिवारिताः स्वर्णसालमयादग्रे मुनियोजनदैघ्यवान् पुष्परागमयः सालकुङ्कुमारुणविग्रहः पुष्परागमयी भूमिर्वनान्युपवनानि च रत्नवृक्षालबालाश्च पुष्परागमया स्मृताः प्राकारो यस्य रत्नस्य तद्रत्नरचिता द्रुमाः वनभूपक्षिणश्चैव रत्नवर्णजलानि च मण्डपमण्डपस्तम्बा सरांसि कमलानि च प्राकारे तत्र यद्यस्त्यात् तत्सर्वं तत्समं भवेत् परिभाषेयमुद्दिष्टा रत्नसालादिषु प्रभो तेजसास्याल्लक्षगुणः पूर्वसालात्परो नृपा दिक्पाला निवसन्त्यत्र प्रतिब्रह्माण्डवर्तिनाम् दिक्पालानां समुष्ट्यात्मा रूपा स्फूर्जद्वरायुधाः पूर्वाशायां समुत्तुङ्गशृङ्गा पूरमरावती नानोपवनसंयुक्ता महेन्द्रस्तत्र राजते स्वर्गशोभा च या स्वर्गे यावती स्यात्ततोऽधिका समष्टिशतनेत्रस्य सहस्रगुणतः स्मृता ऐरावतसमारूढो वज्रहस्तप्रतापवान् देवसेनापरिवृतो राजतेत्रस्य तक्रतुः देवाङ्गनागणयुता सची तत्र विराजते वह्निकोणे वह्निपुरे वह्निपूसदृशी नृपा स्वाहा स्वधा समायुक्तो वह्निस्तत्र विराजते निजवाहनभूषाढ्यो निजदेवगणैर्वृतः यां या शायां यमपुरी तत्र दण्डधरो महान् स्ववठैर्वेष्टितो राजन् चित्रगुप्तपुरोगमैः निजशक्तियुतो बास्वत्तनयोऽस्तियमो महान् नैऋत्यां दिशि राक्षस्यां राक्षसै परिवारितः खड्गदारी स्फुरन्नास्ते निरृतिर्निजशक्तियुक् वारुण्यां वरुणो राजा पाशधारी प्रतापवान् महाजशसमारूढो वारुणी मधुविह्वलः निजशक्तिसमायुक्तो निजयादो गणान्वितः समास्ते वारुणे लोके वरुणानीरताकुलः वायुकोणे वायुलोको वायुस्तत्रादितिष्ठति वायुसाधनसंसिद्धयोगिभिः परिवारितः ध्वजहस्तो विशालाक्षो मृगवाहनसंस्थितः मरुर्गणैर्परिवृतो निजशक्तिसमन्वितः उत्तरस्यां दिशि महान् यक्षलोकोऽस्ति भूमिपा यक्षादिराजस्तत्रास्ते वृद्धिरुद्ध्यादिशक्तिभिः नवभिर्निधिभिर्युक्तस्तुन्दिलोदननायकः मणिभद्रः पूर्णभद्रो मणिमान्मणिकन्दरः मणिभूषो मणिस्रघ्वी मणिकार्मुकदारकः इत्यादि यक्षसेनानि सहितो निजशक्तियुक् ईशानकोणे सम्प्रोक्तो रुद्रलोको महत्तरः अनर्घ्यरत्नखचितो यत्र रुद्रोदिदैवतम् मन्युमान्दीप्तनयनो बद्धपृष्ठमहेषुधिः
स्फूर्जद्धनुर्वामहस्तो दिज्यद्धन्वभिरावृतः स्वसमानैरसङ्ख्यात रुद्रैर्शूलवरायुधैः विकृतास्यैकरालास्यैर्वमद्वह्निभिरावृतः दशहस्तैश्शतकरैस्सहस्रभुजसंयुतैः दशपादैर्दशग्रीवैस्त्रिनेत्रैरुग्रमूर्तिभिः अन्तरिक्षचराये च ये च भूमिचरा स्मृताः रुद्राद्याये स्मृता रुद्रास्त्यै सर्वैश्च समावृतः रुद्राणी कोटिसहितो भद्रकाल्यादिमातृभिः नानाशक्तिसमाविष्टढामर्यादिगणावृतः वीरभद्रादिसहितो रुद्रो राजन् विराजते मुण्डमालाधरो नागवलयो नागकन्दरः व्याघ्रचर्मपरीदानो गजचर्मोत्तरीयकः चिताभस्माङ्गलिप्ताङ्गः प्रमदादिगणावृतः निनदड्डमरुद्वानैर्बदिरीकृतदिन्मुखः अट्टहासास्फोटशब्दैः सन्त्रासितनभस्थलः भूतसङ्गसमाविष्टो भूतावासो महेश्वरः ईशानदिक्पतिः सोऽयं नाम्ना चेशान एव च व्यास उवाच पुष्परागमयादग्रे कुङ्कुमारुणविग्रहः पद्मरागमयः सालो मध्ये भूश्चैव तादृशी दशयोजनवान्दैर्घ्ये गोपुरद्वारसंयुतः तन्मणिस्तम्भसंयुक्ता मण्डपाश्चतशो नृपा मध्ये भुवि समासीनाश्चतुष्षष्टिमिता कलाः नानायुधधरा वीरा रत्नभूषणभूषिताः प्रत्येकलोकस्तासां तु तत्तल्लोकस्य नायकाः समन्तात् पद्मरागस्य परिवार्य स्थिता सदा स्वस्वलोकजनैर्जुष्टा स्वस्ववाहनहेतिभिः तासां नामानि वक्ष्यामि शृणुत्वं जय मे जय पिङ्गलाक्षी विशालाक्षी समृद्धिर्वृद्धिरेव च श्रद्धा स्वाहा स्वधाभिक्या माया संज्ञा वसुन्धरा त्रिलोकदात्री सावित्री गायत्री त्रिदशेश्वरी सुरूपा बहुरूपा च स्कन्दमाताच्युतप्रिया विमला चामला तद्वदरुणी पुनरारुणी प्रकृतिर्विकृतिर्सृष्टिस्थितिः संहृतिरेव च सन्ध्या माता सती हंसी मर्दिका वज्रिका परा देवमाता भगवती देवकी कमलासना त्रिमुखी सप्तमुख्यान्या सुरासुरविमर्दिनी लम्बोष्टी चार्ध्वकेशी च बहुशीर्षा वृकोदरी रथरेखाह्वया पश्चाश्चशिरेका तथा परा गगनवेगा पवनवेगा चैव ततः परम् अग्रे भुवनपाला स्यात् तत्पश्चान्मदनातुरा अनङ्गानङ्गमदना तथैवान्नङ्गमेखला अनङ्गकुसुमा पश्चाद्विश्वरूपासुरादिका क्षयङ्करी भवेश्चक्तिर्रक्षोभ्या च ततः परम् सत्यवादिन्यद प्रोक्ता बहुरूपा शुचिव्रता उदाराख्या च वागीशी चतुष्षष्टिमिता स्मृताः
ज्वलज्जिह्वानना सर्वा वमन्त्यो वह्निमुल्बणम् जलं पिबामः सकलं संहरामो विभावसुम् पवनं स्तम्भयामोऽद्य भक्षयामोऽखिलं जगत् इति वाचं संगिरन्ते क्रोधसंरक्तलोचनाः चापबाणधरा सर्वा युद्धायैर्वोत्सुका सदा दंष्ट्रा कटकटारावैर्भदिरीकृतदिन्मुखाः पिङ्गोर्ध्वकेश्य सम्प्रोक्ताश्चापबाणकरा सदा शताक्षौहिणिका सेनाप्याकैकस्या प्रकीर्तिता एकैकशक्तेः सामर्थ्यं लक्षब्रह्माण्डनाशने शताक्षौहिणिका सेना तादृशी नृपसत्तमा किं न कुर्यात् जगत्यस्मिन्न शक्यं वक्तुमेव तत् सर्वापि युद्धसामग्री तस्मिन् साले स्थिता मुने रथानां गणना नास्ति हयानां करिणां तथा शस्त्राणां गणना तद्वद्गणानां गणना तथा पद्मरागमयादग्रे गोमेदमणिनिर्मितः दशयोजनधैर्घ्येन प्राकारो वर्तते महान् बाष्पजपाप्रसूनावो मध्यभूस्तस्य तादृशी गोमेदकल्पितान्येव तद्वासि सदनानि च पक्षिणस्तम्भवर्याश्च वृक्षा वाप्यः सरांसि च गोमेदकल्पिता एव कुङ्कुमारुणविग्रहः तन्मध्यस्ता महादेव्यो द्वात्रिं सच्चक्तयः स्मृताः नानाशस्त्रप्रहरणा गोमेदमणिभूषिताः प्रत्येकलोकवासिन्यः परिवार्य समन्ततः गोमेदशाले सन्नद्धा पिशाचवदना नृपा स्वर्लोकवासिभिर्नित्यं पूजिताश्चक्रबाहवः क्रोधरक्षे क्षणाभिन्दि पचच्चिन्दिदहेति च वदन्ति सततं वाचं युद्धोत्सुकहृदन्तराः एकैकस्य महाशक्तिर्दशाक्षौहिणिका मता सेना तत्राप्येकशक्तिर्लक्षब्रह्माण्डनाशनी तादृशीनां महासेना वर्णनीया कदं नृपा रथानां नैव गणानां वाहनानां तदैव च सर्वयुद्धसमारम्भस्तत्र देव्या विराजते तासां नामानि वक्ष्यामि पापनाशकराणि च विद्या ह्री पुष्टयः प्रज्ञा सिनी वाली कुहुस्तधा रुद्रा वीर्या प्रभानन्दा पोषिणी रुद्दिधा शुभा कालरात्रिर्महारात्रिर्भद्रकाली कपर्दिनी विकृतिर्दण्डि मुण्डिन्यौ सेन्दुखण्डाशिखण्डिनी निशुम्बशुम्बमधिनी महिषासुरमर्दिनी इन्द्राणी चैव रुद्राणि शङ्करार्धशरीरिणी नारी नारायणी चैव त्रिशूलिन्यपिपालिनी अम्बिकाह्लादिनी पश्चादित्येवं शक्तयः स्मृताः यद्येता कुपिता देव्यस्तदा ब्रह्माण्डनाशनम् पराजयो न चैतासां कदाचित्क्वचिदस्तिः गोमेदकमयादग्रे सद्वज्रमणिनिर्मितः दशयोजनतुङ्गोऽसौ गोपुरद्वारसंयुतः कपाटशृङ्खलाभद्दो नववृक्षसमुज्ज्वलः सालस्तन्मध्यभूम्यादि सर्वं हीरमयं स्मृतम्
गृहाणि वीथयोरत्य महामार्गाङ्गणानि च वृक्षालवालतरवः सारङ्गा अपि तादृशा दीर्घिका श्रेणयो वाप्यस्तडागा कूपसंयुताः तत्र श्रीभुवनेश्वर्या वसन्ति परिचारिकाः एकैका लक्षदासीभिः सेविता मदगर्विताः तालवृन्तकरा काश्चिच्चषकाड्यकराम्बुजाः काश्चित्ताम्बूलपात्राणि धारयन्त्योतिगर्विताः काश्चित्तच्छत्रधारिण्यश्चामराणां विदारिकाः नानावस्त्रधरा काश्चित् पुष्पकराम्बुजाः नानादर्शकरा काश्चित् कुङ्कुमलेपनम् धारयन्त्यः कज्जलं च सिन्दूरचषकं परा काचिच्चित्रकनिर्मात्र्य पादसंवाहने रताः काचित्तु भूषाकारिण्यो नानाभूषाधरापराः पुष्पभूषणनिर्मात्य पुष्पशृङ्गारकारिकाः नानाविलासचतुरा बह्य एवं विधा पराः निबद्धपरिधानीया युवत्यः सकला अपि देवी कृपालेश वशात् तुच्छीकृतजगत्त्रयाः एतादूत्या स्मृता देव्या शृङ्गारमदगर्विताः तासां नामानि वक्ष्यामि शृणु मे नृपसत्तमा अनङ्गरूपा प्रथमाप्यनङ्गमदना परा तृतीया तु ततः प्रोक्ता सुन्दरी मदनातुरा ततो भुवन वेगा स्यात् तदा भुवनपालिका स्यात् सर्वशिशिरानङ्गवदनानङ्गमेखला विद्युद्दाम समानाङ्ग्यक्वणत् काञ्चीगुणान्विताः रणन्मञ्जीरचरणा बहिरन्तरितस्ततः धावमानास्तु शोभन्ते सर्वा विद्युल्लतोपमाः कुशला सर्वकार्येषु वेत्रहस्ताः समन्ततः अष्टदिक्षु तदैतासां प्राकाराद्बहिरेव च सदनानि विराजन्ते नानावाहनहेतिभिः वज्रशालादग्रभागे सालो वैढूर्यनिर्मितः दशयोजनतुङ्गोऽसौ गोपुरद्वारभूषितः वैढूर्यभूमि सर्वापि गृहाणि विविधानि च वीध्योरध्या महामार्गा सर्वे वैढूर्यनिर्मिताः वापी कूपतडागाश्च स्रवन्तीनां तटानि च वालुका चैव सर्वापि वैढूर्यमनिर्मिता तत्राष्टदिक्षु परितो ब्राह्म्यादीनां च मण्डलम् निजैर्गणैर्परिवृतं व्राजते नृपसत्तम प्रतिब्रह्माण्डमातॄणां ता समष्टय ईरिताः ब्राह्मी महेश्वरी चैव कौमारी वैष्णवी तथा वाराही च तदेन्द्राणि चामुण्डा सप्तमातरः अष्टमी तु महालक्ष्मीर्नाम्ना प्रोक्तास्तु मातरः ब्रह्मा रुद्रादिदेवानां समाकारास्तु ता स्मृताः जगत्कल्याणकारिण्य स्वस्वसेना समावृताः तत्सालस्य चतुर्द्वाशु वाहनानि महेशितुः सज्जानि नृपते सन्ति सालं काराणि नित्यसः दन्तिनः कोटिशो वाः कोटिशशिबिकास्तथा हंसा सिंहाश्च गरुडा मयूरा वृषभास्तथा।
तैर्युक्तास्यन्दनास्तद्वत्कोटीशो नृपनन्दना पार्ष्णिग्राहसमायुक्ताद्वजैराकाशचुम्बिनः कोटिशस्तु विमानानि नानाचिह्नान्वितानि च नानावादित्रयुक्तानि महाध्वजयुतानि च वैधूर्यमणिसालस्याप्यग्रे सालः परस्मृतः दशयोजनतुङ्गोऽसाविन्द्रनीलास्मनिर्मितः तन्मध्यभूस्तथा वीध्यो महामार्गा गृहाणि च वापी कूपतडागाश्च सर्वे तन्मणिनिर्मिताः तत्र पद्मं तु सम्प्रोक्तं बहुयोजनविस्तृतम् षोडशारं दीप्यमानं सुदर्शनमिवापरम् तत्र षोडशशक्तीनां स्थानानि विविधानि च सर्वोपस्करयुक्तानि समृद्धानि वसन्ति हि तासां नामानि वक्ष्यामि शृणु मे नृपसत्तमा कराळी विकराळी च तधोमा च सरस्वती श्रीदुर्गोषा तदा लक्ष्मी श्रुतिश्चैव स्मृतिद्रुतिः श्रद्धामेदामतिकान्तिरार्या षोडशशक्तयः नीलजीमूतसङ्काशा करवालकराम्बुजाः समाकेटकधारिण्यो युद्धो प्राकान्तमानसाः सेनान्यः सकलायेता श्रीदेव्या जगदीशितुः प्रतिब्रह्माण्डसंस्थानां शक्तीनां नायिका स्मृताः ब्रह्माण्डक्षोभकारिण्यो देवी शक्त्युपबृंहिताः नानारदसमारूढा नानाशक्तिभिरन्विताः एतत्पराक्रमं वक्तुं सहस्रास्योऽपि न क्षमः इन्द्रनीलमहासालादग्रे तु बहुविस्तृतः मुक्ताप्राकार उदिदो दशयोजनदैर्घ्यवान् मध्यभूपूर्ववत्रोक्ता तन्मध्येष्टदलाम्बुजम् मुक्तामणिगणाकीर्णं विस्तृतं तु सकेसरम् तत्र देवी समाकारा देव्या युदधरा सदा सम्प्रोक्ता अष्टमन्त्रिण्यो जगद्वार्ता प्रबोधिकाः देवी समानभोगास्ता इङ्गितज्ञास्तु पण्डिताः कुशला सर्वकार्येषु स्वामी कार्यपरायणाः देव्यभिप्रायबोध्यस्ताश्चतुरा अतिसुन्दराः नानाशक्तिसमायुक्ता प्रतिब्रह्माण्डवर्तिनाम् प्राणिनां ता समाचारं ज्ञानशक्त्या विदन्ति च तासां नामानि वक्ष्यामि मत्तः शृणु नृपोत्तमा अनङ्गकुसुमा प्रोक्ताप्यनङ्गकुसुमातुरा अनङ्गमदना तद्वनङ्गमदनातुरा भुवनपाला गगनवेगा चैव ततः परम् शशिरेखा च गगनरेखा चैव ततः परम् पाशाङ्कुशवरा भीतिधरा अरुणविग्रहः विश्वसम्बन्धिनीं वार्तां बोधयन्ति प्रतिक्षणम् मुक्तासालादग्रभागे महामारकतोपरः सालोत्तमः समुद्दिष्टो दशयोजनदैर्घ्यवान् नानासौभाग्यसंयुक्तो नानाभोगसमन्वितः मध्यभूस्तादृशी प्रोक्ता सदनानि तदैव च षट्कोणमत्र विस्तीर्णं कोणस्तादेवता शृणुः पूर्वकोणे चतुर्वक्त्रो गायत्री सहितो विधिः
कुंडिकाक्ष गणाबीति दंडायुधर पर तथायुधरा देवी गायत्री परदेवता वेदाः सर्वे मूर्तिमन्तः शास्त्राणि विविधानि च स्मृतयश्च पुराणानि मूर्तिमन्ति वसन्तिः ये ब्रह्म विग्रहः सन्ति गायत्री विग्रहाश्च ये व्याहृतीनां विग्रहाश्च ते नित्यं तत्र सन्तिः रक्षः कोणे शंखचक्र गदाम्बुजकराम्बुजा सावित्री वर्तते तत्र महाविष्णुश्च तादृशः ये विष्णु विग्रहः सन्ति मच्च कूर्माधयो किलाः सावित्री विग्रहा ये च ते सर्वे तत्र सन्ति हि वायुकोणे परस्वक्षमाला भयवरान्वितः महारुद्रो वर्तते त्र सरस्वत्यपि तादृशी ये तु रुद्रभेदास्युर्दक्षिणास्यादयो नृपा गौरीभेदाश्च ये सर्वे ते तत्र निवसन्ति हि चतुष्षष्ट्यागमा ये च ये चान्येऽप्यागमा स्मृताः ते सर्वे मूर्तिमन्त्रश्च तत्रैव निवसन्ति हि अग्निकोणे रत्नकुम्भं तदा मणिकरण्डकम् दधानो निजहस्ताभ्यां कुबेरोदननायकः नानावीधी समायुक्तो महालक्ष्मी समन्वितः देव्यानिधिपतिस्त्वास्ते स्वगुणैः परिवेष्टितः वारुणे तु महाकोणे मदनोरतिसंयुतः पाशाङ्कुशधनुर्बाणधरो नित्यं विराजते शृङ्गारामूर्तिमन्तस्तु तत्र सन्निहिता सदा ईशानकोणे विघ्नेशो नित्यं पुष्टिसमन्वितः पाशाङ्कुशधरो वीरो विघ्नहर्ता विराजते विभूतयो गणेशस्य याया सन्ति नृपोत्तमा ताः सर्वा निवसन्त्यत्र महेश्वर्यसमन्विताः प्रतिब्रह्माण्डसंस्थानां ब्रह्मादीनां समष्टयः एते ब्रह्मादय प्रोक्ता सेवन्ते जगदीश्वरम् महामारकतस्याग्रे शतयोजनदैर्घ्यवान् प्रवासालोऽस्त्यपरः कुङ्कुमारुण विग्रहः मध्यभूस्तादृशी प्रोक्ता सदनानि च पूर्ववत् तन्मध्ये पञ्चभूतानां स्वामिन्यः पञ्च सन्ति च हृल्लेखा गगनरक्ता चतुर्धेतुकराळिका महोच्चुष्मा पञ्चमी च पञ्चभूतसमप्रभाः पाशाङ्कुशवराभीतिधारिण्योमितभूषणाः देवी समानवेषाढ्या नवयौवनगर्विताः प्रवालसालदग्रे तु नवरत्नविनिर्मितः बहुयोजनविस्तीर्णो महासालोऽस्ति भूमिपा तत्र चाम्नाय देवीनां सदनानि बहून्यपि नवरत्नमयान्येवा तडागाश्च सरांसि च श्रीदेव्या येऽवतारास्युस्ते तत्र निवसन्ति हि महाविद्या महाभेदा सन्ति तत्रैव भूमिपा निजा वरुणदेवीभिर्निजभूषणवाहनैः सर्वदेव्यो विराजन्ते कोटिसूर्यसमप्रभाः सप्तकोटिमहामन्त्रदेवता सन्ति तत्र हि नवरत्नमयादग्रे चिन्तामणिगृहं महत्
तत्रत्यं वस्तुमात्रं तु चिन्तामणि विनिर्मितं सूर्योद्गारोपलैस्तद्वत् चन्द्रोद्गारोपलैस्तदा विद्युत्प्रभोपलैस्तम्बा कल्पितास्तु सहस्रशः येषां प्रभाभिरन्तस्थं वस्तु किञ्चिन्न दृश्यते। व्यास उवाच तदेव देवी सदनं मध्यभागे विराजते सहस्रस्तंभ संयुक्ता चत्वारस्तेषु मंडपाः श्रृंगारमंडपश्चैको मुक्तिमंडप एव च ज्ञानमंडपसंज्ञस्तु तृतीयः परिकीर्तितः एकांतमंडपश्चैव चतुर्थः परिकीर्तितः नानावितान संयुक्ता नानाधूपैस्तु धूपिताः कोटिसूर्यसमाकान्त्या ब्राजन्ते मण्डपाशुभाः तन्मण्डपानां परितः काश्मीरवनिका स्मृता मल्लिका कुन्दवनिका यत्र पुष्पलका स्थिताः असङ्ख्याता मृगमदैः पूरितास्तत्स्रवा नृपा महापद्माटवी तद्वद्रत्नसोपाननिर्मिता सुधारसेन संपूर्णा गुञ्जन्मत्तमधुव्रता हंसकारुण्डवाकीर्णा गन्धपूरितदिक्तटा वनिकानां सुगन्धैस्तु मणिद्वीपं सुवासितम् श्रृङ्गारमण्डपे देव्यो गायन्ति विविधैस्वरैः सभासदो देववरा मध्ये श्रीजगदम्बिका मुक्तिमण्डप मध्ये तु मोचयत्यनिशं शिवा ज्ञानोपदेशं कुरुते तृतीये नृपमण्डपे चतुर्थमण्डपे चैव जगद्रक्षा विचिन्तनं मन्त्रिणी सहिता नित्यं करोति जगदम्बिका चिन्तामणिगृहे राजन् शक्तितत्त्वात्मकैः परैः सोपानैर्दशभिर्युक्तो मञ्चकोऽप्यधिराजते ब्रह्मविष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः एते मञ्चकुरा प्रोक्ता फलकस्तु सदाशिवः तस्योपरि महादेवो भुवनेशो विराजते या देवी निजलीलार्धं द्विधा भूता बभूवः सृष्ट्यादौ तु स एवायं तदर्धाङ्गो महेश्वरः कन्दर्पदर्शनासोऽद्यत्कोटिकन्दर्पसुन्दरः पञ्चवक्त्रस्त्रिनेत्रश्च मणिभूषणभूषितः हरिणाभीतिपरशून्वरं च निजबाहुभिः ददानः षोडशाब्दोऽसौ देवः सर्वेश्वरो महान् कोटिसूर्यप्रतिकाशश्चन्द्रकोटिसुशीतलः शुद्धस्फटिकसङ्कासस्त्रिणेत्रशीतलद्युतिः वामाङ्के सन्निषण्णास्या देवी श्रीभुवनेश्वरी नवरत्नगणाकीर्णा काञ्चीधामविराजिता तप्तकाञ्चन सन्नद्धवैधूर्याङ्गदभूषणा कनच्रीचक्रताटङ्कविटङ्कवदनाम्बुज ललाटकान्तिविभवा विजितार्धसुधाकरा बिम्बकान्तितिरस्कारी रथच्छदविराजिता लसत्कुङ्कुमकस्तूरी तिलकोद्भासितानना दिव्यचूडामणिस्पारच्चञ्चन्द्रकसूर्यका उद्यत्कविसमस्वच्च नासाभरणभासुरा चिन्ताकलम्बितस्वच्च मुक्ता गुच्छविराजिता पाटीरपङ्ककर्पूरा कुङ्कुमालङ्कृतस्तनी विचित्रविविधा कल्पा कम्बुसङ्काशकन्धरा दाडिमीपलबीजाभा दन्तपङ्क्तिविराजिता अनर्घ्यरत्नघटितमुकुटाञ्चितमस्तका मत्तालिमाला विलसद्लकाढ्यमुखाम्भुजा कलङ्ककार्श निर्मुक्ता शरच्चन्द्रनिभानना
जाह्नवी सलिला वर्त शोभिना विभूषिता माणिक्य शकला भद्ध मुद्रिकांगुलिभूषिता पुंडरीक दलाकारा नयनत्रय सुंदरी कल्पिताश्च महारागा पद्मरागोज्वल प्रभा रत्न किंकिनिका युक्ता रत्न कंकण शोभिता मणिमुक्ता सरापारा लसत् पदक संतति रत्नांगुलि प्रवितत प्रभा जाललसत्करा कंचुकी गुंपिता पारा नाना रत्नतति द्युति मल्लिका मोदिदमिल्ला मल्लिकाली सरावृता सुवृत्त निबिडोत्तुंगा कुचभारालसा शिवा वरपाशां कुशाभीति लसद्बाहुचतुष्टया सर्वश्रृंगार वेशाड्या सुकुमारांगवल्लरी सौंदर्यधारा सर्वस्वा निर्व्याजकरुणामयी निज संलाप माधुर्या विनिर्भर्सित कश्चपि कोटि कोटि रविंदूनां कांतिं या बिभ्रति परा नाना सखीभिः दासीभिः तदा देवांगनादिभिः सर्वाभिः देवताभिस्तु समन्तात् परिवेष्टिता इच्छा शक्त्या ज्ञान शक्त्या क्रिया शक्त्या समन्विता लज्जा तुष्टि तदा पुष्टि कीर्ति कांति क्षमा दया बुद्धिर्मेधा स्मृतिर्लक्ष्मीर्मूर्तिमत्योऽङ्गना स्मृताः जया च विजया चैवाप्यजिता चापराजिता नित्या विलासिनी दोर्घ्री त्वघोरा मंगला नवा पीठशक्तय एतास्तु सेवन्ते यां पराम्बिकाम् यस्यास्तु पार्श्वभागेस्तु निधितौ शङ्खपद्मकौ नवरत्नवः नद्यः तथा वै काञ्चनस्रवाः सप्तधातुवः नद्यो निधिभ्यान्तु विनिर्गताः सुधा सिन्ध्वन्तगामिन्यस्ताः सर्वानृपसत्तमा सा देवी भुवनेशानि त्वद्वामाङ्के विराजते सर्वे सत्त्वं महेशस्य यत्सङ्गादेव नान्यथा चिन्तामणिगृहस्यास्य प्रमाणं शृणु भूमिपा सहस्रयोजनायामं महान्तस्तत्र चक्षते तदुत्तरे महाशाला पूर्वस्माद्विगुणा स्मृताः अन्तरिक्षगतं त्वेतं निराधारं विराजते संकोचश्च विकाशश्च जायतेस्य निरन्तरम् पटवत्कार्यवशतः प्रलये सर्जने तथा शालानां चैव सर्वेषां सर्वकान्तिपरावधि चिन्तामणिगृहं प्रोक्तं यत्र देवी महोमयी ये ये उपासकाः सन्ति प्रतिब्रह्माण्डवर्तिनः देवेषु नागलोकेषु मनुष्येष्वितरेषु च श्रीदेव्यास्ते च सर्वेऽपि व्रजन्त्यत्रैव भूमिपा देवी क्षेत्रे ये त्यजन्ति प्राणान् देव्यर्चने रताः ते सर्वे यान्ति तत्रैव यत्र देवी महोत्सवा घृतकुल्या दुग्धकुल्या दधिकुल्या मधुस्रवाः स्यन्दन्ति सरितः सर्वास्तदा मृतवः पराः द्राक्षारसवः काश्चिच्चम्बूरसवः पराः आम्रेक्षुरसवाहिन्यो नद्यस्तास्तु सहस्रशः मनोरथपला वृक्षा वाप्यः कूपास्तदैव च यथेष्टपानफलदा नन्यूनं किञ्चिदस्ति हि न रोगफलितं वापि जरा वापि कदाचन न चिन्ता न च मात्सर्यं कामक्रोधादिकं तथा सर्वे युवानः सस्त्रीका सहस्रादिच्च वर्चसः भजन्ति सततं देवीं तत्र श्रीभुवनेश्वरीं केचित् सलोकतापन्ना केचित् सामीप्यतां गताः
सरूपतां गता केचित् सार्षितां च परे गताः या यास्तु देवतास्तत्र प्रतिब्रह्माण्डवर्तिनां समष्टयस्थितास्तास्तु सेवन्ते जगदीश्वरीं सप्तकोटिमहामन्त्रा मूर्तिमन्त उपासते महाविद्याश्च सकला साम्यावस्थात्मिकां शिवाम् कारण ब्रह्म रूपां तां माया शबल विग्रहां इत्तं राजन्मया प्रोक्तं मणिद्वीपं महत्तरं न सूर्यचंद्रौ नो विद्युत् कोटयोग्निस्तदैव च एतस्य भासा कोट्यं सा कोट्यं सेनापि ते समाः क्वचिद् विद्रुम संकाशं क्वचिन् मरकतच्छवि विद्युद्भानुसमच्चायं मध्यसूर्यसमं क्वचित् विद्युत्कोटिमहाधारा सारकान्तिततं क्वचित् क्वचित् सिन्दूरनीलेन्द्रा माणिक्यसदृशच्छवि हीरसारमहागर्भा दगद्दगितदिक्तटं कान्त्यादावानलसमं तप्तकाञ्चनसन्निभम् क्वचिच्चन्द्रोपलोद्गारं सूर्योद्गारं च कुत्रचित् रत्नश्रृङ्गिसमायुक्तं रत्नप्राकारगोपुरं रत्नपत्रैर्रत्नफलैर्वृक्षैश्च परिमण्डितं नृत्यन्मयूरसङ्घैश्च कपोतरणितोज्ज्वलं कोकिलाकाकलीलापैश्शुकलापैश्च शोभितं सुरम्यरमणीयाम्बुलक्षावधिसरोवृतम् तन्मध्यभागविलसद्विकचद्रत्नपङ्कजैः सुगन्धिभिः समन्तात्तु वासितं शतयोजनम् मन्दमारुतसम्भिन्ना चलद्रुमसमाकुलम् चिन्तामणिसमूहानां ज्योतिषावितताम्बरम् रत्नप्रभाभिरभितो दगद्दगितदिक्तटम् वृक्षव्रातमहागन्धव्रातव्रातसुपूरितम् धूपधूपायितं राजन्मणिदीपायुतोज्ज्वलम् मणिजालकसच्चिद्रतरलोधरकान्तिभिः निन्मोहजनकं चैतद्दर्पणोदरसंयुतम् ऐश्वर्यस्य समग्रस्य शृङ्गारस्याखिलस्य च सर्वज्ञाताया सर्वायास्तेजसश्चाखिलस्य च पराक्रमस्य सर्वस्य सर्वोत्तमगुणस्य च सकलाया दयायाश्च समाप्तिरिह भूपते राज्ञ आनन्दमारभ्य ब्रह्मलोकान्तभूमिषु आनन्दाये स्थिता सर्वे तेत्रैवान्तर्भवन्ति हि इति ते वर्णितं राजन्मणिद्वीपं महत्तरम् महादेव्या परं स्थानं सर्वलोकोत्तमोत्तमम् एतस्य स्मरणात् सद्यः सर्वं पापं विनश्यति प्राणोत्क्रमणसन्धौ तु स्मृत्वा तत्रैव गच्छति अध्यायपञ्चकं त्वेतत्पटे नित्यं समाहितः भूतप्रेतपिशाचादिबाधा तत्र भवेन्नहि नवीनगृहनिर्माणे वास्तुयागे तदैव च पठितव्यं प्रयत्नेन कल्याणं तेन जायते।